Subscribe and share my channel Sudarsana. శ్రీ ఏకాక్షర గణపతి కవచము. నమస్తస్మై గణేశాయ సర్వవిఘ్న వినాశినే కార్యారంభేషు సర్వేషు పూజితో యః సురైరపి. పార్వత్యువాచ భగవన్ దేవదేవేశ లోకానుగ్రహకారకః ఇదానీం శ్రోతృమిచ్ఛామి కవచం యత్ప్రకాశితం. ఏకాక్షరస్య మంత్రస్య త్వయా ప్రీతేన చేతసా వదైతద్విధివద్దేవ యది తే వల్లభాస్మ్యహం. ఈశ్వర ఉవాచ శృణు దేవి ప్రవక్ష్యామి నాఖ్యేయమపి తే ధ్రువం. ఏకాక్షరస్య మంత్రస్య కవచం సర్వకామదం యస్య స్మరణమాత్రేణ న విఘ్నాః ప్రభవంతి. త్రికాలమేకకాలం వా ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ. भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते. इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि. अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथैवं कवचं देवी दुर्लभं भुवि मानवैः. गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्. तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्. एकाक्षरस्य मन्त्रस्य गणकश्चिर्षिरीरितः त्रिष्टुप् विघ्नेशो देवता परिकीर्तिता. गम्भीरं सिक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः. ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पासं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं. शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि. कवचं गणेशो मे शिरः पातु मालं पातु गजाननः. नेत्रे गणपतिः पातु गजकर्णः श्रुती मम. कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः. मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः. जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः. वाचं विनायकः पातु कण्ठं पातु मदोत्कटः. स्कन्दौ पातु गजस्कन्दौ बाहू मे विघ्ननाशिनः. हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः. हृदयं मे गणपति हृदरं मे महोदर.
पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिसो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायुव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु आधो मूषकवाहनः दिवा क्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पासाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं श्रुतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् धारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षमारणोच्चाटनं वसं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवर्धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं स
सिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्रीरुद्रयामले पार्वती परमेश्वर संवादे एकाक्षरगणपतिकवचं सम्पूर्णम्. Subscribe and share my channel Sudarsana.